भट्टः सूडा एल् भट्ट इति अफीशियल्। अहं बास्टन् नगरे वसामि। मम धर्मपत्नी चन्द्रवदना अत्र अस्ति। अहं शंकराचार्य वृद्धो याति गृहीत्वा दंडम तदपि न मुंचति आशापिंडम। I am one of those आशापिंडम। Still संस्कृत भाषा में अति प्रिया, अतः अहम अत्र अस्मि। सर्वेभ्यो नमः। क्षम्यतां नमस्ते। मम नाम पद्मा सुगवनम्। अहं तिरुपतिनगरे वसामि। तत्र तिरुमलतिरुपतिदेवस्थानस्य सङ्गीतनृत्यकलाशाला अस्ति। तस्मिन् अहं सङ्गीत अध्यापिका अस्मि। अत्र एका कान्सर्ट् टूर् कृतम् अहम् आगवती केनडां प्रति। नमस्ते। अहं शारदा वरदराजन् बास्टन्तः आगतवती अस्मि। अत्र द्विवारं पूर्वमेव आगतवती आसम्। अनन्तरं मध्ये कानिचन वर्षाणि मया आगन्तुं न शक्तं। तद् सुसन्दर्भः जातः। अहं संस्कृतभारत्याम् अहमपि कार्यकर्त्री अध्यापिका अपि अस्मि। अमेरिकादेशम् आगत्य 15 वर्षाणि अभवन्। यत्किञ्चित् संस्कृतं मया ज्ञातं तस्य वितरणं करोमि तावदेव। अधिकतया वक्तुं वैशिष्ट्यं नास्ति। नमस्कारः। मम नाम पद्मकुमारः। अहम् अधुना न्यूयार्क् नगरे वसामि। अहं संस्कृतभारत्याः पूर्णकालिककार्यकर्ता अस्मि। अधुना संस्कृतभारत्याः अमेरिकादेशस्य आर्गनैसिङ्ग् सेक्रेटरी सङ्घटनमन्त्री इति दायित्वं निर्वहामि। नमस्कारः। अहं गिरिधरः। बास्टन्तः अहमपि वस्तुतः बास्टन्तः बृहत् डेलिगेशन् वर्तते। महान् सन्तोषः मम। गर्वितोऽस्मि अहं। तर्हि बास्टन् नगरस्य समीपे अवाया इति कार्यालये पूर्वं नार्टल् इति आसीत्, कनाडादेशस्य एव संस्था। इदानीम् अमेरिकादेशस्य अवाया इति संस्थया सः विभागः क्रीतः इति कारणात् अवाया कार्यालये अहं कार्यं कुर्वन् अस्मि। मम व्यवसायः तु सङ्गणकक्षेत्रे कम्प्यूटर् टेक्नालजि मध्ये अहं साफ्ट्वेर् इञ्जिनियर् अस्मि। परन्तु संस्कृते मम आसक्तिः 12 वर्षेभ्यः पठन् अस्मि। बाल्ये अपि किञ्चित् अधीतवान्, परन्तु बाल्ये ततः पलायितवान् अपि, परन्तु पुनरागतवान् अहम्। इदानीं संस्कृतभारत्याः कार्यकर्ता च तत्र उत्तरदायित्वं मम वर्तते। तत्र शिक्षकः अपि अस्मि। यद्यपि अल्पज्ञः, यत्किमपि मया ज्ञायते तद् अन्यान् अहं पाठयामि। मेगिल् मध्ये यदा अरविन्दशर्मा महाभागैः एतत् सम्मेलनम् आरब्धं 2005 तमे वर्षे, तदा तु आगन्तुम् अशक्तः। परन्तु अनन्तरवर्षात् 2006 तः प्रतिवर्षं भाग्यवशात् अत्र उपस्थितो अस्मि अहम्। इतोपि वर्धताम् एतदिति मम आशा। मम भागः अपि प्रतिवर्षं भूयताम् इति मम आशा। नमस्कारः। मम नाम चन्द्रवदना भट्। अहं बास्टन् नगरे वसामि। मम नाम शुभम्। अहं टोरोण्टो क्षेत्रे वसामि। अहं मैगिल् विश्वविद्यालये छात्रः अस्मि स्म, किन्तु अद्य अहं सितम्बर् मासात् अहं न्यायविद्यालये विद्याप्रारम्भं करिष्यामि। मम नाम रामकृष्णभट्टः इति। टोरोण्टोस्थ शृङ्गेरी देवालये अर्चकरूपेण कार्यं कुर्वन् अस्मि।
अहं तु 2010 मध्ये केनडा देशं प्रति आगतवान्। भाग्यवशात् अरविन्दशर्ममहोदयैः अत्र आगन्तुम् अवकाशः दत्तः इति सन्तोषम् अनुभवामि। धन्यवादः। मम नाम वनेसा, मेक्सिको से आई। संस्कृत नहीं बोलती लेकिन थोड़ा हिंदी बोलती हूँ। मैं इधर हूँ क्योंकि संस्कृत सीखना चाहती हूँ। नमस्कार। My name is Raj Shukla. I'm not very proud to say that I don't know, I don't speak Sanskrit, but I do understand Hindi and I can write it, so I think it will be very easy for me to pick it up. I wish to learn Sanskrit. I heard about the Sanskrit conference, so that's why I came to attend. And I will speak to Dr. Sharma about whether I can attend the classes, yes or no. And I would very much appreciate if you can accommodate me in the classes. Namaskar. नमस्ते, अहं डॉक्टर हेमामूर्ति अस्मि। अहम् आट्वातः आगच्छामि अद्य एव प्रातःकाले। तत्र अहं वैमानिकतन्त्रज्ञा अस्मि। अतः संस्कृतभारत्याः इदानीं अहं कार्यकर्त्री एव अस्मि। अतः तत्र टोराण्टो नगरे अहं किञ्चित् पाठयामि वेदान्त सोसैटी मध्ये। अहं भवतः सह किञ्चित् वार्तालापं कृतवती एव पत्रेण। तथा एव अहं McGill यूनिवर्सिटी मध्ये अरविन्दशर्ममहोदयस्य किञ्चित् सम्पर्कम् अभवत्। तस्मिन् सम्मेलने प्रतिवर्षे अहम् आगन्तुम् इच्छामि, अपि आगच्छामि। तर्हि प्रथम प्रस्तुत्यर्थं साम्प्रतं श्रीरामकृष्णभट्टमहोदयाः प्रार्थ्यन्ते। तत्र भवतां विषयः ज्ञानादेव तु कैवल्यम्। स्थातुमिच्छति विषयः भक्तिरोचनाय। ओम नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंश ऋषिभ्यो नमो महभ्यो नमो गुरुभ्यः। नमोस्तु सभायै। शुभेस्मिन् सन्दर्भे शङ्करभगवत्पादैः प्रतिपादित ज्ञानादेव तु कैवल्यम् इतीदं विषयम् अधिकृत्य यथामति प्रस्तूयते। सुखदुःखमोहात्मकत्वेन प्रतीयमानस्य कार्यभूतस्य अस्य प्रपञ्चस्य साक्षात् ब्रह्मणि ब्रह्म शक्त्या एव उत्पन्नम् इति श्रुतिषु श्रूयते एव। विविधविध सुखदुःख रागद्वेष शीतोष्णादि वैचित्र्येऽस्मिन् प्रपञ्चे निमग्नानां जनानां संसारिणां अज्ञाननिवृत्तिस्तु केवलात् ज्ञानादेव भवति इति अद्वैतवेदान्तिनाम् उद्घोषः। तच्च ज्ञानं नित्यत्वात् निरतिशयत्वात् आत्यन्तिकं मोक्षं प्रापयति इत्यत्र नास्ति संशयलेशः। मोक्षस्य अपरयाभिधेयापि वर्तते एव। मुक्तिः, कैवल्यं, निश्रेयसं, निर्वाणं, भद्रम् इत्यादि रूपेण शास्त्रे प्रसिद्धोऽस्ति। अस्ति मोक्ष साधन विषये महती विप्रतिपत्तिः भिन्न भिन्न आचार्याणां मतानुसारेण। तत्र पंचदा प्रसिद्धतया पंचदा विभक्ता सालोक्यमुक्तिः, सारूप्यमुक्तिः, सायुज्यमुक्तिः, सामीप्यमुक्तिः, कैवल्यम् इति भेदेन। तत्रादौ सालोक्यमुक्तिः
उपास्य देवता लोकप्राप्तिः सालोक्यमुक्तिः इत्युच्यते। तादृशदेवतायाः समीपे वसनं सामीप्यमुक्तिः इत्युच्यते। तादृशदेवतायाः शरीरसदृशशरीरसम्पादनं सारूप्यमुक्तिः इत्युच्यते। तादृशदेवताः तादात्म्यापत्तिः सायुज्यम् इत्युच्यते। अन्तिमं भवति कैवल्यम्। आत्यन्तिकदुःखनिवृत्तिपूर्वक विशिष्ट ब्रह्मात्मैक्यज्ञानसम्प्राप्तिः ब्राह्मी स्थितिः कैवल्यम् इत्युच्यते। अन्तिमं कैवल्यमेव प्रसिद्धमस्ति, उपनिषत्सु अपि बहुत्र प्रतिपादितं। पूर्वे यदुक्तं तत्सर्वं प्रसिद्धः अस्ति, परन्तु सा च मुक्तिः सावशेषः भवति इति कारणात् कैवल्यमेव विशिष्टतया स्वीकुर्वन्ति शास्त्रे। अत्र अस्ति भिन्नभिन्नमतानाम् आचार्याणां मतानुसारेण महती विप्रतिपत्तिः। तत्रादौ कर्मटाः सङ्गिरन्ते मीमांसकाः, कर्म एव मुक्तिसाधनम् इति। यतोहि काम्यकर्मणा उत्तमजन्मप्राप्तिर्भवति, निषिद्धकर्मणा हीनजन्मप्राप्तिर्भवति। अतः तयोः परित्यागः कर्तव्यः। नित्यकर्मणा अनुष्ठानेन पापनाशः भवति। अतः नित्यकर्माणि अनुष्ठानं कर्तव्यं। नित्यकर्मस्य अनुष्ठानं कर्तव्यमेव। पुण्यपापनाशात् नित्यकर्म अनुष्ठानेनैव अनायासेन मोक्षः सिद्ध्यति इति कर्मटाः सङ्गिरन्ते। एवञ्च वेदान्तिषु केचन अङ्गीक्रियन्ते ज्ञानकर्मसमुच्चय एव मोक्षसाधनम् इति। तत्र वाक्यमपि श्रूयते एव, तेन इति ब्रह्मवित् पुण्यकृत् इति। एतत् श्रुतिवाक्यं। यः ब्रह्मवित् सः पुण्यविदपि, अर्थात् पुण्यसहित कर्मसहित ब्रह्मज्ञानेन मोक्षं प्राप्नोति इति अस्य श्रुतेः अभिप्रायः। तत्प्राप्तिहेतुर्विज्ञानं कर्मचोक्तं महामुने इति स्मृतिः। अर्थात् मोक्षसाधनं प्रति तत्प्राप्तिहेतुर् कर्मचोक्तं, कर्माणि अपि साधनानि भवन्ति इति अस्य स्मृतेः अभिप्रायः। अपि च स्वाध्यायो अध्येतव्यः इत्येतद् विधिवाक्यं साङ्गवेदाध्ययनं विधत्ते। एषा विधिः यदि विधेः अङ्गीकरणं न क्रियेत अनुचिता भवति। पूर्वतन्त्रे कर्मविचारः कृतः, उत्तरतन्त्रे ब्रह्ममीमांसा कृता। अतः विधेः स्वीकरणात् ज्ञानकर्मसमुच्चय एव मोक्षं प्रति कारणम् इत्यर्थः स्वीकर्तव्यः इति केचन सङ्गिरन्ते वेदान्तिषु। एवञ्च माध्वमतानुयायिनः हरिप्रसादादेव मुक्तिः इति। हरिः यमनुगृह्णाति, अर्थात् यस्योपरि हरिः प्रसन्नो भवति तस्य भगवत् प्राप्तिरूप मोक्षः लभ्यते इति। यमैवैष वृणते तेन लभ्यः इति श्रुतिं ते प्रमाणयन्ति। अपि च भगवद्गीतायाम् अपि वर्तते एव, मच्चित्तः सर्वा दुर्गाणि मत्प्रसादात् तरिष्यति इति। परमात्मप्रसादादेव सर्वक्लेशहानिर्भवति इति अस्य स्मृतेः अभिप्रायः। अपि च यस्य प्रसादात् परमार्थिरूपात् संसारान्मुच्यते नापरेण इतीदं गीतावचनम् अपि परमात्मप्रसादादेव
संसारान्मुक्तिः इति कृत्वा हरिप्रसाद एव मोक्षसाधनम् इति माध्वाः सङ्कीर्यन्ते। केचन रामानुजा मतानुयायिनः एवं सङ्कीर्यन्ते भक्तिः अथवा अपराभिधेया प्रपत्तिरेव साक्षात् मोक्षकारणम्। ते प्रमाणयन्ति माञ्चयो व्यभिचारेण भक्तियोगेन सेवते इति। सगुणान् समतीत्येन ब्रह्मभूयाय कल्पते। अव्यभिचरितभक्त्या यः परमात्मानं सेवते सः प्रकृतगुणबन्धविनिर्मुक्तः सन् परमात्मसाक्षात्काररूपमोक्षं प्राप्नोति इति ते अङ्गीकुर्वन्ति। भक्त्या एव श्रेयः सिद्ध्यति इति ते प्रमाणयन्ति। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु इति गीतावचनं। तत्र वाक्यान्तरमपि ते प्रदर्शयन्ति। मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। प्रपत्तिः इत्युक्ते शरणागतिः इत्यर्थः। यः परमात्मानम् अन्तर्यामी परमात्मानं शरणं गच्छति सः सः वैकुण्ठरूपलोकं शाश्वतवैकुण्ठलोकं सम्प्राप्नोति। स एव मोक्षः इति तेषाम् अभिप्रायः। अपि च तत्र प्रमाणमपि ते दर्शयन्ति। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। गीतावचनं ते दर्शयन्ति। तमेव शरणं गच्छ सर्वभावेन भारत। तमेव इत्युक्ते परमात्मानमेव शरणं गच्छ। परमात्मसाक्षात्कारादेव वैकुण्ठरूपलोकेन भवतः मुक्तिः सिद्ध्यति इति तेषाम् अभिप्रायः। अत्र सिद्धान्तः कैवल्यरूपमोक्षप्राप्तिस्तु न कर्मणा जन्यते केवलादेव ब्रह्मात्मैक्यज्ञानादेव सिद्ध्यति इति सिद्धान्तः। कर्मणा मोक्षः सिद्ध्यति इति पक्षस्तु असाधुरेव। यतोहि नित्यशुद्धसिद्धमोक्षः ब्रह्मस्वरूपात् ब्रह्मभावरूपात् नित्यसिद्धः सः अन्यत्र न कुत्रापि लभ्यते एव। अत एव कर्मणा एव नोपपद्यते, कर्मणा न सिद्ध्यति इति सूत्रभाष्ये तत्त्वसमन्वयात् इत्यस्मिन् सूत्रव्याख्यानावसरे भगवत्पादैः प्रतिपादितं ब्रह्मभावरूपमोक्षः न कर्मणा उत्पद्यते नोत्पाद्यः नापि संस्कार्यः न आदेयः नित्यसिद्धः इति। चतुर्विधद्रव्यविलक्षणत्वात् मोक्षः कर्मसाध्यो न भवति। तदुक्तं बहुत्र श्रुतिरपि विद्यते एव। ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणः। यद्यपि कर्मानुष्ठानेन वयं लोकान्तरं गच्छामः, परन्तु पुण्यस्य समाप्त्यनन्तरं पुनः अत्रैव आगन्तव्यं भवति। गतागतं कामकामा लभन्ते, अपि च क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्यादि श्रुतिस्मृतिभ्यः पुण्यक्षय अनन्तरम् अस्मिन्नेव लोकं पुनः आगन्तव्यमेव भवति इति श्रुतेः स्मृति अभिप्रायः। परीक्षलोकान् कर्मचितान् ब्राह्मणः निर्वेदमाजान् नास्त्यकृतः कृतेन इति स्मृति मुण्डकोपनिषदि अपि वर्तते एव। अपि च कृतस्य कर्मणः फलम् अपि एकस्मिन्नेव अनुभोक्तुं न शक्यते एव। नित्यकर्मणः अपि फलमस्ति। कर्मणा पितृलोकः इति ज्ञाननिरपेक्षस्य तस्य स्वर्ग इत्यभिधानः कर्मणा लभ्यते इत्युक्तत्वात् कर्मफलस्यापि फलमनुभोक्तुं जन्म प्राप्तव्यमेव भवति। अनिष्टमिष्टं मिश्रं च त्रिविधः कर्मणः फलम् इति गीतावचनमपि प्रमाणयति। नित्यकर्मणमपि फलमस्ति इति। अतः कर्मफलमनुभोक्तुं जन्म प्राप्तव्यमेव भवति।
तमेव विदित्वा अतिवृत्तिमेति नान्यः पन्था विद्यते यनाय इति श्रुतिः स्वप्रकाश स्वयं प्रकाशस्वरूप परमात्मानं यः अभेदेन विजानाति तस्य भगवत् प्राप्तिरूप मोक्षः अत्रैव लभ्यते इत्युक्तत्वात् मोक्षस्य न कर्मापेक्षा। यदि ज्ञानस्य कर्मणः अपेक्षा उच्येत मोक्षस्य अनित्यत्वं प्रसज्येत। मोक्षस्य अनित्यत्वं न केनापि अङ्गीक्रियते, अतः मोक्षः कर्मसाध्यः इति वक्तुं न शक्यते एव। ज्ञानकर्मसमुच्चयः अपि वक्तुं न शक्यते। पूर्वोक्तरीत्या अविद्यानिवृत्तिस्तु ज्ञानेनैव सम्भवति। ब्रह्मभावरूपः मोक्षः नित्यसिद्धः कर्मणा नोत्पद्यते। ब्रह्मज्ञानस्य कर्मापेक्षा नास्त्येव। अतः ज्ञानकर्मणः समुच्चयः अपि भवितुं नार्हति। कर्मानुष्ठानार्थम् अहं कर्ता अहं भोक्ता इत्यादि ज्ञानं वर्तते, परन्तु ब्रह्मज्ञाने तादृशज्ञानं नास्त्येव। नाहं कर्ता नाहं भोक्ता शुद्धब्रह्मैवाहमस्मि इत्यादि ज्ञानं वर्तते। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः इति गीतावचनमपि वर्तते एव। कर्तृत्वं कर्मत्वं किमपि न भवति इति। अतः अनयोः विरुद्धस्वभावत्वात् न हि एकत्र समावेशः सम्भवति। कर्मसहितज्ञानेन मोक्षः यदि प्राप्येत तस्य मोक्षस्य अनित्यत्वमेव प्रसज्येत। अपि च स्वाध्यायो अध्येतव्यः इत्येतद् विधिवाक्यमपि ज्ञानसहितस्य कर्म मोक्षमिति न बोधयति, परन्तु कर्मस्य साफल्यं कर्मणः साफल्यम् उच्यते इत्येव अर्थः स्वीकरणीयः। यथा शुश्रुत उक्तग्रन्थे एकस्यैव चिकित्साविधानम् एकस्यैव रोगस्य कारणम् इति वक्तुं न शक्यते, रोगान्तरस्यापि भवितुम् अर्हति। तथैव अत्रापि स्वाध्यायोऽध्येतव्यः इत्येतद् विधिवाक्यमपि कर्मणः विद्यते विधिः विधानोति इत्येव अर्थः न स्वीकरणीयः। ज्ञानस्यापि भवितुम् अर्हति एव। तत्प्राप्तिहेतुर्विज्ञानं कर्मचोक्तं महामुने इतीदं वाक्यं साक्षात् कर्म एव मोक्षसाधनम् इति न वदति, परन्तु कर्मानुष्ठानेन चित्तशुद्धिमुत्पाद्य साधनानुष्ठानद्वारेण ज्ञानं सम्पादयितुं योग्यतां प्राप्नोति इत्येव अर्थः अत्र विद्यते। माध्वमतायुनायनाम् अभिप्रायमपि असाधुरेव, यतोहि तमेव विदित्वा किमिति नान्यः पन्था विद्यते अयनाय इति श्रुतेः विरोधः सम्भवात्। यमैवैष वृन्ते तेन लभ्यः इति श्रुतिरपि परमात्म अनुग्रहात् परमात्म साक्षात्कारेण अज्ञाननिवृत्तिर्भवति, अज्ञाननिवृत्तिद्वारा ज्ञानेनैव परमात्मा भेदः सम्भवति इत्येव उच्यते, न तु परमात्म अनुग्रहेण। अर्थात् यत्र अज्ञानस्य निवृत्तिर्भवति तदा ज्ञानोत्पत्तिर्भवति इत्येव साक्षात्काररूपः मोक्षः एव अर्थः स्वीकरणीयः। यस्य प्रसादात् इत्यत्रापि साक्षात्कारणं नोक्तम् अनुग्रहकारणम् उक्तम् इत्यर्थः एव स्वीकरणीयः। श्रवण तत्त्वसाक्षात्कारार्थम् अनुकूलं कल्पयति भक्तिः इत्येव अर्थः स्वीकरणीयः। रामानुज मतानुयायिनाम् अपि अभिप्रायः श्रुतिस्मृतिविरुद्ध एव भवति। महनीयविषये प्रीतिर्भक्तिः इत्येतत् वचनं माहात्म्यज्ञानपूर्वक अन्तःकरणवृत्तिविशेष एव भवति भक्तिः, परन्तु शुद्धब्रह्मभावरूप मोक्षौ मोक्षवृत्तौ अन्तःकरणवृत्तिः एव न भवति। भक्तिः इत्युक्ते अन्तःकरणवृत्तिः। ब्राह्मी स्थितौ तावत् अन्तःकरणवृत्तिरेव न भवति। अतः तादृशवृत्तेः अभावात् ब्रह्मभावरूप शुद्धमोक्षस्य साधनं भवितुं नार्हत्येव।
माञ्चयो व्यभिचारेण भक्तियोगेन सेवते इति वचनमपि साक्षात् कारणं नोच्यते भक्त्या ज्ञानं सम्पाद्य ज्ञानेनैव मोक्षः इत्येतदर्थः अत्र स्पष्टतया अवगम्यते। मन्मना भवोद्भक्तो इत्यत्रापि केवल भगवता सर्वात्मभावमेव उक्तं, न तु भक्तिः अत्र मोक्षसाधनं भवति इति नोच्यते। सर्वात्मभावमे मद्भाव समाश्रित्य ततः ज्ञानेन मोक्षं सम्प्राप्नुहि इत्येव अर्थः अत्रापि स्वीकरणीयः। न स पुनरावर्तते अत्र ब्रह्म समश्नुते इत्यादि श्रुतिप्रमाणेन मोक्षप्राप्त्यर्थं लोकान्तरं गन्तव्यम् इति नास्ति नियमः। अस्मिन्नेव लोके यदा ज्ञानोत्पत्तिर्भवति अस्मिन्नेव क्षणे तस्य मुक्तिः भवति। अत एव उक्तम् अत्र ब्रह्म समश्नुते। यस्य अज्ञाननिवृत्तिर्भवति तस्य झटित्येव ज्ञानस्य मोक्षः एव सिद्ध्यति इत्येव अर्थः स्वीकरणीयः। अत्र श्रुतिरपि विद्यते एव, बहूनि श्रुतिवाक्यानि विद्यन्ते। अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते तत्र को मोहः कः शोकः एकत्वमनुपश्यतः इति केनोपनिषदि। ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति स्मृतौ स यो ह वै तत्परमं ब्रह्म वेद ब्रह्मैव भवति बृहदारण्यकोपनिषदि। ज्ञानी त्वात्मैव मे मतम् गीतायां ज्ञानवान् मां प्रपद्यते भगवद्गीतायां तरति शोकम् आत्मवित् आत्मशोकम् आत्मवित् शोकं तरति। आत्मवित् इत्युक्ते विद् ज्ञाने इत्यर्थः, ज्ञानेनैव सः शोकं तरति इत्यर्थः एव स्वीकरणीयः। क्षेत्रज्ञं चापि मां विद्धि इति भगवद्गीतायाम् आदौ उक्त्वा जीवात्मानं परमात्मभावम् उद्दिश्य अध्यायपरिसमाप्त्यन्ते उक्तं भगवता मद्भक्त एतद्विज्ञाय मद्भावा एव उपपद्यते। मद्भाव इत्युक्ते सर्वात्मभावम् इत्येतदर्थः अत्र स्वीकरणीयः। अत एव भाष्येपि मद्भाव इत्युक्ते सर्वात्मभावं भगवता उपदिष्टम् इति भाष्ये विद्यते। मुण्डकोपनिषदि अपि विद्यते एव। ज्ञानप्रसादेन विशुद्धसत्त्वः ज्ञानप्रसादेन इति ज्ञानम् इति स्पष्टतया उक्तत्वात् ज्ञानप्रसादेन एव सिद्ध्यति इत्यर्थः स्वीकरणीयः। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः गीतावचनमपि प्रमाणम् इत्येवं रूपेण बहुत्र श्रुतिस्मृतिषु विद्यते ज्ञानादेव तु कैवल्यम् इति। यः ईश्वरार्पणबुद्ध्या कर्म करोति तस्य चित्तशुद्धिद्वारा विवेकवैराग्यादिकं सम्पाद्य श्रवणमननादिकं कर्तुं योग्यतां सम्पाप्नोति। ततः सद्गुरुणा उपदिष्टतत्त्वज्ञानेन निरन्तरनिधिध्यासनेन यदा परिपक्वो भवति तदा ब्रह्मसाक्षात्काररूपमोक्षः सिद्ध्यति, तस्य मोक्षः सिद्ध्यति इत्येतदर्थः स्वीकरणीयः। इत्येवं रूपेण शङ्करभगवत्पादैः सप्रमाणैः समर्पितज्ञानादेव तु कैवल्यम् इत्येतद् श्रेयस्करः इत्युक्त्वा विरम्यते। सन्ति प्रश्नाः? शङ्करभगवत्पादस्य भाष्ये ज्ञानादेव कैवल्यं कस्मिन् भाष्ये ज्ञानादेव तु कैवल्यम् इति भाष्येन एतत्तु ज्ञानादेव तु कैवल्यम् इति स्मृतिवाक्यं। परन्तु सर्वत्र भाष्ये उच्यते एव ज्ञानादेव। गतदिने मया दृष्टः अत्र गीता अपि प्रदत्तमासीत्। अत्र मदति ज्ञानिनां ज्ञानफलम् अत भक्तियोगेन मां सेव्यन्ते अत्रापि उक्तमस्ति। अस्मिन् पृष्ठे ज्ञानफलं यस्मात् मदतीनं कर्मणां 15 आरम्भे एव ज्ञानिनां च ज्ञानफलम् अतः भक्तियोगेन मां सेव्यन्ते। आदौ एव यस्मात् मददीनं कर्मिणां कर्मफलं
ज्ञानिनाञ्च ज्ञानफलम् इति। कर्मफलमित्युक्ते यज्ञयागादिद्वारा काम्यकरणा निषिद्धकर्मणापि भवति, यत् ज्ञानं भवति तत् कर्मफलमेव भवति। ज्ञानफलमित्युक्ते उपनिषद्वाक्यद्वारा यत् श्रवणमनननिधिध्यासनेन यत् साक्षात्काररूप ज्ञानं भवति तदेव ज्ञानफलमित्युच्यते। यतः तत्र प्रक्रिया वर्तते एव। यतोहि प्रक्रिया तु भाष्ये क्वचित् द्रष्टुं शक्यते। समग्ररूपेण यदा अध्ययनं कुर्मश्चेत् प्रक्रिया एवम् अस्ति: श्रवणं, मननं, निधिध्यासनम्, अन्ते निधिध्यासनं, समाधिः इति। समाधौ तावत् विविधा प्रक्रिया विद्यते। सविकल्पकसमाधिः, निर्विकल्पसमाधिः इति। सविकल्पकसमाधौ भक्तिः अपि भवितुम् अर्हत्येव, यतोहि तत्र विकल्पसहितः वर्तते। निर्विकल्पकसमाधौ तावत् तत्र ध्यात्रध्याने परित्यज्य क्रमाध्येयैकगोचरम् एकमेव भवति, ध्येयमेकः भवति, किमपि न भवत्येव। तादृशनिर्विकल्पकसमाधिः एव सर्वत्र ज्ञाने अङ्गीकुर्वन्ति इत्यर्थः। भवद्भिः उक्तं कर्मणा केवलं तत्र मोक्षः प्राप्यते, अनित्यमोक्षः। कर्मणा मोक्षः न सिद्ध्यते, परन्तु तत्र लोकान्तरगमनं सिद्ध्यति। कर्मणा यथा स्वर्गादिकं प्राप्तुं शक्नुमः, कर्मणा मोक्षस्य प्राप्यते इत्यत्र कुत्रापि वेदे स्पष्टतया नोक्तं। लोकान्तरगमनम् उच्यते एव। उपनिषत्सु अपि ब्राह्मणे, आरण्यके, संहितायाम् अपि च उपनिषत्सु अपि कुत्रापि न द्रष्टुं शक्नुमः। परन्तु तर्हि पुण्यानां क्षयपर्यन्तं तर्हि लोकान्तर गमनं वर्तते, तदनन्तरं पुनर्जन्म भवेत्। अनित्यमोक्षः इत्यपि पदं भवता तत्र उपयुक्तम्। अनित्यमोक्षः तर्हि तद् विषये अनित्यमोक्षः इति नास्ति। मोक्षः अनित्यत्वं यदि कर्मसहितज्ञानेन मोक्षः सिद्ध्येत तर्हि स च मोक्षः अनित्य एव प्रसज्येत इति। यतोहि कर्मस्य नित्यत्वं कर्मणः नित्यत्वं न केनापि अङ्गीक्रियते। कर्मसहितज्ञानेन मोक्षस्य नित्यत्वम् अङ्गीक्रियत, यतोहि विरुद्धस्वभावत्वात्। न ह्येकत्र विरुद्धस्वभावत्वात् एकत्र समावेशः न भवत्येव, अतः अनित्यत्वमेव प्रसज्यते मोक्षस्य। रामानुजमतानुयायिन अन्ये च ये माध्वाः अन्यत्र ये विद्यन्ते तेपि भक्त्या मोक्षः सिद्ध्यति इत्युक्ते वैकुण्ठलोकं प्राप्नोति इत्यर्थः ते स्वीकुर्वन्ति। यतोहि तेषां समीपेपि नास्ति साक्षात् भक्त्या एव मोक्षः सिद्ध्यति, हरिप्रसादे वा अथवा जीवात्मपरमात्म ते अन्ततो गत्वा तेपि लोकान्तरं मोक्षः इत्युक्ते निर्विशेषस्वरूपः सुखस्वरूपः इति अङ्गीकुर्वन्ति। परन्तु अन्ततो गत्वा ते अपि अङ्गीकुर्वन्ति ज्ञानम् इत्येव अङ्गीकुर्वन्ति। तत्र अवकाशः एव नास्ति, यतोहि श्रुतिस्मृतिषु सर्वत्रापि साक्षात् ज्ञानेनैव मोक्षकारणम् इत्युक्ते यदि ज्ञानं सम्प्राप्यते तदा एव मोक्षः। विकल्पः एव नास्ति तत्र। तर्हि ज्ञानेन एव मोक्षसम्प्राप्तिः, कुकर्मणां तत्र कुकर्मभिः तत्र बाधा भवितुम् अर्हति किम्? ज्ञानं परन्तु पूर्वकृतं कर्म तत् प्रारब्धकर्म भोक्तव्यमेव। यदि ज्ञानं सञ्जातं भवतः पूर्वजन्मनि कृत कर्मफलं वर्तते, तत्सर्वम् अनुभोक्तव्यमेव भवति। तर्हि तदनन्तरम् एव ज्ञानप्राप्तिः अथवा पूर्वं ज्ञानप्राप्तिः यदा कदापि एवमपि भवितुं शक्यते। यस्य कस्यचित् ज्ञानोत्पत्तिर्सञ्जाता सः एवमेव भवितुं शक्यते, परन्तु तस्य पूर्वजन्मनि कृत कर्मफलभोगः वर्तते एव।
तत् फलभोगम् अनुभोक्तव्यं तस्य शरीरादिकं भवत्येव। यतः जनकादयः जनकमहर्षिः यद्यपि सः राजर्षिः तस्य ज्ञानप्राप्तिर्जाता परन्तु तस्य कर्मफलभोगः आसीत्। सः कर्मफलभोगक्षयपर्यन्तं तस्य शरीरादिकं वर्तते एव। यस्य फलादिकं समाप्तिर्भवति तदा झटित्येव तस्य ब्रह्मभावरूपमोक्षः सिद्ध्यति। अर्थात् शरीरः नश्यति इत्येवर्थः। गणितशास्त्रे नेसेसरी एंड सफिशिएंट कंडीशन इति भवति। तर्हि कर्मफलानां भोक्ति तद् नेसेसरी, सफिशिएंट तु केवलं तत्र ज्ञानोत्पत्तिः भोक्तव्यमेव भवति। यथा कथञ्चित् अहं तत्र ज्ञानं सञ्जातं कर्मफलस्य भोजनम् अहं न करोमि इति वक्तुं न शक्यते। किमर्थम् इत्युक्ते भवता स्वयमेव कृतस्य कर्मफलभोगः तेनैव कर्तव्यमेव भवति। तर्हि योगशास्त्रानुसारं ये समाधिं प्राप्नुवन्ति जीवन्मुक्ताः ते अस्मिन् लोके अपि स्थित्वा कर्म कुर्वन्ति तर्हि समाधिं प्राप्य प्रायः ज्ञानेन तत्र भवति। परन्तु तत्र राजयोगः अपि तैः क्रियते यथा महर्षिणा जनकेन, तर्हि तस्य कर्म अपि इतोपि कुर्वन्ति तर्हि तस्य फलं तैः अनुभोक्तव्यमेव। सुकर्म वा कुकर्म तर्हि कदा तेषां तर्हि मोक्षः एव न प्राप्स्यते भवति। एवं नास्ति। तत्र द्विविधा प्रक्रिया वर्तते। एका तत्र तत्सर्वं सविकल्पकसमाधिः। यदि निर्विकल्पकसमाधिद्वारा ज्ञानं सम्प्राप्नोति तस्य शरीरमित्युक्ते सः ज्ञानी जडवत् भवति। तस्य स्वरूपं जडवत् भवति। वयं पश्यामः तं एषः किमपि न जानाति इति वयं भावयामः, परन्तु सः ज्ञानी। तस्य एवमस्ति, सः किमपि कर्तुं शक्नोति। तस्य शरीरस्य वा मनबुद्ध्यादिकं न भवत्येव। सः शरीरादिकं भवति, परन्तु सम्पर्कः न भवति, जडवत् भवति। कर्मफलस्य क्षयपर्यन्तम् अनुभोक्तव्यम् इति उच्यते, परन्तु अनुभवे पुनः कर्म क्रियते किम्? अथवा अनुभोक्तव्यं परन्तु कर्मणा विना अनुभोक्तव्यं। तेन कुकर्म कृतम् अथवा सुकर्मं वा कृतं, निषिद्धकर्मं वा कृतं, तस्य फलस्य लेपः न भवत्येव तस्य। यतोहि ज्ञानं सम्प्राप्तं। पूर्वे यत् कृतं तत् नश्यति, शरीरपातानन्तरं साक्षात् मोक्षमेव सिद्ध्यति। परन्तु अनुभवकाले ज्ञानोत्पत्त्या तर्हि नूतनकर्म तु न क्रियते, केवलम् अनुभवः एव भवति। जडरूपेण अनुभवः भवति, परन्तु नूतनकर्म न क्रियते। तर्हि नूतनपाप वा पुण्यसम्पादनं न भवति। एतत् वयं तत्रापि मुक्तौ जीवन्मुक्तिः सद्योमुक्तिः इत्येतत् सर्वं वर्तते। वयम् अधुना यत् चिन्तनं कृतम् अधुना एतत् जीवन्मुक्तिः इति। जीवति सः, परन्तु मुक्तौ। सद्योमुक्तौ एवं नास्ति। सद्योमुक्तौ तावत् साक्षात् ज्ञानमेव सम्प्राप्नोति सः, शरीरादिकमपि न भवत्येव तस्य। तत्र मुक्तौ अपि बहुविधः वर्तते मुक्तिविषये। जडवस्तूनां तर्हि मोक्षः वर्तते किम्? जडवस्तूनां मोक्षः नास्ति। यतोहि जीवमेव न भवति। ते नित्यमुक्ताः। एवमेव ते मुक्ताः। एवमपि वक्तुं न शक्यते, यतोहि सर्वत्रापि चैतन्यं वर्तते। आत्मा परमात्मा सर्वव्यापी, अतः ते नित्यमुक्ताः। अत्र नास्ति तत्र नास्ति इति वक्तुं न शक्यते, सर्वान्तर्यामित्वात्।
मम मनसि अपि योगद्वयं वर्तते। आदौ तर्हि भवता चतुर्धा मोक्षस्य व्याख्या कृता। हाँ, पंचमी मया केवलं चतुर्धा ज्ञातमासीत्। यद् सारूप्य सायुज्य अन्ते कैवल्यम् इति उपनिषत्सु सर्वत्र विद्यते इति कृत्वा भगवत्पादैः कैवल्यस्य कृते बहुत्र व्याख्यानाः वयं भाष्ये द्रष्टुं शक्नुमः इति कृत्वा कैवल्यमपि पञ्चधा पञ्चमत्वेन अङ्गीकुर्वन्ति। साधु अस्ति। यतस्तु यदि केवलं चत्वारः भागाः स्वीक्रियन्ते तर्हि एवं कथ्यते विद्वद्भिः यत् सायुज्ये एव कैवल्यस्य समावेशो भवति। सायुज्ये इति तद् एकात्म्यम् ब्रह्मैकात्म्यं परन्तु तत्रापि लोकप्राप्तिर्भवति तत्र ज्ञानं साक्षात् प्राप्नोति इति नास्ति। तर्हि सायुज्यस्य साक्षात् नास्ति। अन्ततो गत्वा तत्र तस्यापि मोक्षत्वं स्वीकुर्वन्ति परन्तु ज्ञानोत्पत्तिर्भवति भवितव्यमेव भवति तत्रापि किन्तु ऐक्यात्मभावं तादात्म्यभावः यदा भवति साक्षात्कारः भवति चेदेव ज्ञानोत्पत्तिर्भवति चेदेव तादात्म्यभावं भवति। ज्ञानोत्पत्तिर्नास्ति इत्युक्ते तत्र तादात्म्यभावमेव न भवति। तर्हि भगवत्पादैः पञ्चधापि स्वीकुर्वन्ति मोक्ष अस्माकं विरोधः नास्ति इति अन्यत्र चतुर्षु विरोधः नास्ति इति नास्ति भवितुं शक्नोति तत्र नास्ति अस्माकं विप्रतिपत्तिः परन्तु यत्र तादात्म्यं भवति तत्र ज्ञानम् अवश्यमेव भवितव्यमेव इति ज्ञानद्वारा एव मोक्षः न तु एतत् सर्वं यदुक्तं प्रक्रिया तत्सर्वैः मोक्षप्राप्तिस्तु न भवति। अन्यः प्रश्नः भवता तद् समाधिमार्गेण निर्विकल्प सविकल्प निर्विकल्प आदि भेदेन व्याख्यातं किन्तु तत् प्रसिद्धः प्रसङ्गः अष्टावक्रजनकयोः संवादः। तदन्ते तात्कालिकं ज्ञानं जनकेन प्राप्तं तत्र न समाधिरासीत् परन्तु अन्ततो सः अपि पुनः प्रश्नं पृष्ट्वा साक्षात्कारं तु अनुष्ठानद्वारा यदा अस्माभिः समाधिशब्दः प्रयुज्यते तदा निदिध्यासनं पश्चात् आसने स्थातव्यं मनसः एकाग्रत्वम् एतत् सर्वं विधीयते पश्चात् तत्र मनोलयः एतत् सर्वं किन्तु अस्मिन् प्रसङ्गे एतत् सर्वं न सञ्जातं साक्षात् तात्कालिकं ज्ञानं यथा यत् कुत्र अस्ति बक्स् बिल्डिङ्ग् इति तर्हि कोऽपि स्पष्टं कुर्यात् तर्हि एवमस्ति तत्र न समाधि तद् आदिना तत्र ज्ञानस्य स्वरूपम् एवम् इति वक्तुं न शक्यते यतोहि ज्ञानं विविधं सविकल्पं निर्विकल्पकं चेत् सविकल्पकं ज्ञानं सर्वमपि भवितुं शक्यते परन्तु निर्विकल्पकं ज्ञानम् एकमेव भवति तत्र तस्य जनकस्य सविकल्पकं ज्ञानं समुत्पन्नं सर्वदापि गुरुणा यद् बोध्यते तत् शिष्य स्वीकरोति तत् सविकल्पकज्ञानमेव साम्प्रतम् एतादृश्याम् अवस्थायां ज्ञानोत्पत्तिर्शक्यते इति प्रतिभाति एतादृशेन प्रसङ्गेन भवान् कथयति सविकल्पमस्ति किन्तु तत्र न एवं कथितं तत्र अष्टावक्रेण एवं न कथितं यद् भवता इति सविकल्पं ज्ञानं प्राप्तम् इति न कथितम्
तत्तु प्रस्थितः यद् भवान् मुक्तः जनकस्य वामदेवः इत्येते ते नित्यमुक्ताः। यद्यपि ते मुक्ताः परन्तु लोकसङ्ग्रहार्थं ते तदेव लोकसङ्ग्रहार्थं कुर्वन्ति। तदेतत् चिन्तनीयं भवति यद् तर्हि बहवः प्रसङ्गाः सन्ति अद्वैत वेदान्ते यत् साक्षात् ज्ञानलाभः। पश्चात् कथापि तादृशी वर्तते। यदि शङ्करेण एतत् ज्ञान उत्पत्ति शङ्करस्य वचनेन एव तत् कोऽपि कुष्ठः आसीत्। सत्यं। यद्यपि ज्ञानप्रक्रिया विशिष्टा वर्तते, ज्ञानप्रक्रिया ज्ञानोत्पत्तिप्रकारः बृहदारण्यक उपनिषदि स्पष्टतया उक्तमस्ति। ज्ञानोत्पत्तिः कथं भवति, तत्र आदौ सर्वत्रापि ज्ञानोत्पत्तौ सविकल्पकं भवत्येव। साक्षात् निर्विकल्पकज्ञानोत्पत्तिः न भवति। सविकल्पकज्ञानोत्पत्तिद्वारा कश्चन समयान् व्यतीत्वा सः निर्विकल्पकम् अवाप्नोति। एतत् सामान्यरूपेण कथ्यते। अहं किं कथयामि, यथा अधीयते अद्वैतवेदः अद्वैतवादः, तर्हि एवं प्रतिभाति यत् मन्ये द्वौ मार्गौ, आदौ सविकल्पज्ञानं, पश्चात् निर्विकल्पज्ञानं, पश्चात् मोक्षः। किन्तु केषुचित् प्रसङ्गेषु साक्षात् निर्विकल्पं ज्ञानं भवति। तथा तस्य शक्तिः अथवा तस्य पूर्वजन्म संस्कारेण शक्यते भवितुं शक्यते। साक्षात् निर्विकल्पं एवम् उत्पितः।